वन्देवाञ्छितलभाय चन्द्रार्धकृतशेखरां सिंहारूढां त्रिशूलाढ्यां चन्द्रघण्टां यशस्विनीं वन्दे वाञ्छितलभाय चन्द्रार्धकृतशेखरां सिंहारूढां त्रिशूलाढ्यां चन्द्रघण्टा यशस्विनीं वन्दे वाञ्छितलभाय चन्द्रार्धकृतशेखरां सिंहारूढां त्रिशूलाढ्यां चन्द्रघण्टा यशस्विनीं वन्दे वाञ्छितलभाय चन्द्रार्धकृतशेखरां सिंहारूढां त्रिशूलाढ्यां चन्द्रघण्टां यशस्विनीं वन्दे वाञ्छितलभाय चन्द्रार्धकृतशेखरां सिंहारूढां त्रिशूलाढ्यां चन्द्रघण्टा यशस्विनीं वन्दे वाञ्छितलभाय चन्द्रार्धकृतशेखरां सिंहारूढां त्रिशूलाढ्यां चन्द्रघण्टा यशस्विनीं वन्दे वाञ्छितलभाय चन्द्रार्धकृतशेखरां सिंहारूढां त्रिशूलाढ्यां चन्द्रघण्टां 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 यशस्विनीं वन्दे वाञ्छितलभाय चन्द्रार्धकृतशेखरां सिंहारूढां त्रिशूलाढ्यां चन्द्रघण्टा यशस्विनीं वन्दे वाञ्छितलभाय चन्द्रार्धकृतशेखरां
सिंहारूढां त्रिशूलाढ्यां चन्द्रघण्टा यशस्विनीं वन्दे वाञ्छितलभाय चन्द्रार्धकृतशेखरां सिंहारूढां त्रिशूलाढ्यां चन्द्रघण्टां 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 यशस्विनीं वन्दे वाञ्छितलभाय चन्द्रार्धकृतशेखरां
सिंहारूढां त्रिशूलाढ्यां चन्द्रघण्टां यशस्विनीं वन्दे वाञ्छितलभाया चन्द्रार्धकृतशेखरां सिंहारूढां त्रिशूलाढ्यां चन्द्रघण्टां यशस्विनीं वन्दे वाञ्छितलभाया चन्द्रार्धकृतशेखरां सिंहारूढां त्रिशूलाढ्यां चन्द्रघण्टां यशस्विनीं वन्दे वाञ्छितलभाया चन्द्रार्धकृतशेखरां सिंहारूढां त्रिशूलाढ्यां चन्द्रघण्टां यशस्विनीं वन्दे वाञ्छितलभाया चन्द्रार्धकृतशेखरां सिंहारूढां त्रिशूलाढ्यां चन्द्रघण्टां यशस्विनीं वन्दे वाञ्छितलभाया चन्द्रार्धकृतशेखरां सिंहारूढां त्रिशूलाढ्यां चन्द्रघण्टां यशस्विनीं वन्दे वाञ्छितलभाया चन्द्रार्धकृतशेखरां सिंहारूढां त्रिशूलाढ्यां चन्द्रघण्टां यशस्विनीं वन्दे वाञ्छितलभाया चन्द्रार्धकृतशेखरां सिंहारूढां त्रिशूलाढ्यां चन्द्रघण्टां यशस्विनीं वन्दे वाञ्छितलभाया चन्द्रार्धकृतशेखरां सिंहारूढां त्रिशूलाढ्यां चन्द्रघण्टां यशस्विनीं वन्दे वाञ्छितलभाया चन्द्रार्धकृतशेखरां सिंहारूढां त्रिशूलाढ्यां चन्द्रघण्टां यशस्विनीं वन्दे वाञ्छितलभाया चन्द्रार्धकृतशेखरां सिंहारूढां त्रिशूलाढ्यां चन्द्रघण्टां यशस्विनीं वन्दे वाञ्छितलभाया चन्द्रार्धकृतशेखरां सिंहारूढां त्रिशूलाढ्यां चन्द्रघण्टां यशस्विनीं वन्दे वाञ्छितलभाया चन्द्रार्धकृतशेखरां सिंहारूढां त्रिशूलाढ्यां चन्द्रघण्टां यशस्विनीं वन्दे वाञ्छितलभाया चन्द्रार्धकृतशेखरां सिंहारूढां त्रिशूलाढ्यां चन्द्रघण्टां यशस्विनीं वन्दे वाञ्छितलभाया चन्द्रार्धकृतशेखरां सिंहारूढां त्रिशूलाढ्यां चन्द्रघण्टां यशस्विनीं वन्दे वाञ्छितलभाया चन्द्रार्धकृतशेखरां सिंहारूढां त्रिशूलाढ्यां चन्द्रघण्टां यशस्विनीं वन्दे वाञ्छितलभाया चन्द्रार्धकृतशेखरां सिंहारूढां त्रिशूलाढ्यां चन्द्रघण्टां यशस्विनीं वन्दे वाञ्छितलभाया चन्द्रार्धकृतशेखरां सिंहारूढां त्रिशूलाढ्यां चन्द्रघण्टां यशस्विनीं वन्दे वाञ्छितलभाया चन्द्रार्धकृतशेखरां सिंहारूढां त्रिशूलाढ्यां चन्द्रघण्टां यशस्विनीं वन्दे वाञ्छितलभाया चन्द्रार्धकृतशेखरां
सिंहारूढां त्रिशूलाढ्यां चन्द्रघण्टा यशस्विनीं वन्दे वाञ्छितलभाया चन्द्रार्धकृतशेखरां सिंहारूढां त्रिशूलाढ्यां चन्द्रघण्टां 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 यशस्विनीं वन्दे वाञ्छितलभाया चन्द्रार्धकृतशेखरां
सिंहारूढां त्रिशूलाढ्यां चन्द्रघण्टां यशस्विनीं वन्दे वाञ्छितलभाया चन्द्रार्धकृतशेखरां सिंहारूढां त्रिशूलाढ्यां चन्द्रघण्टां यशस्विनीं वन्दे वाञ्छितलभाया चन्द्रार्धकृतशेखरां सिंहारूढां त्रिशूलाढ्यां चन्द्रघण्टां यशस्विनीं वन्दे वाञ्छितलभाया चन्द्रार्धकृतशेखरां सिंहारूढां त्रिशूलाढ्यां चन्द्रघण्टां यशस्विनीं वन्दे वाञ्छितलभाया चन्द्रार्धकृतशेखरां सिंहारूढां त्रिशूलाढ्यां चन्द्रघण्टां यशस्विनीं वन्दे वाञ्छितलभाया चन्द्रार्धकृतशेखरां सिंहारूढां त्रिशूलाढ्यां चन्द्रघण्टां यशस्विनीं वन्दे वाञ्छितलभाया चन्द्रार्धकृतशेखरां सिंहारूढां त्रिशूलाढ्यां चन्द्रघण्टां यशस्विनीं वन्दे वाञ्छितलभाया चन्द्रार्धकृतशेखरां सिंहारूढां त्रिशूलाढ्यां चन्द्रघण्टां यशस्विनीं वन्दे वाञ्छितलभाया चन्द्रार्धकृतशेखरां सिंहारूढां त्रिशूलाढ्यां चन्द्रघण्टां यशस्विनीं वन्दे वाञ्छितलभाया चन्द्रार्धकृतशेखरां सिंहारूढां त्रिशूलाढ्यां चन्द्रघण्टां यशस्विनीं वन्दे वाञ्छितलभाया चन्द्रार्धकृतशेखरां सिंहारूढां त्रिशूलाढ्यां चन्द्रघण्टां यशस्विनीं वन्दे वाञ्छितलभाया चन्द्रार्धकृतशेखरां सिंहारूढां त्रिशूलाढ्यां चन्द्रघण्टां यशस्विनीं वन्दे वाञ्छितलभाया चन्द्रार्धकृतशेखरां सिंहारूढां त्रिशूलाढ्यां चन्द्रघण्टां यशस्विनीं वन्दे वाञ्छितलभाया चन्द्रार्धकृतशेखरां सिंहारूढां त्रिशूलाढ्यां चन्द्रघण्टां यशस्विनीं वन्दे वाञ्छितलभाया चन्द्रार्धकृतशेखरां सिंहारूढां त्रिशूलाढ्यां चन्द्रघण्टां यशस्विनीं वन्दे वाञ्छितलभाया चन्द्रार्धकृतशेखरां सिंहारूढां त्रिशूलाढ्यां चन्द्रघण्टां यशस्विनीं वन्दे वाञ्छितलभाया चन्द्रार्धकृतशेखरां सिंहारूढां त्रिशूलाढ्यां चन्द्रघण्टां यशस्विनीं वन्दे वाञ्छितलभाया चन्द्रार्धकृतशेखरां सिंहारूढां त्रिशूलाढ्यां चन्द्रघण्टां यशस्विनीं वन्दे वाञ्छितलभाया चन्द्रार्धकृतशेखरां सिंहारूढां त्रिशूलाढ्यां चन्द्रघण्टां यशस्विनीं वन्दे वाञ्छितलभाया चन्द्रार्धकृतशेखरां
सिंहारूढां त्रिशूलाढ्यां चन्द्रघण्टा यशस्विनीं वन्दे वाञ्छितलभाया चन्द्रार्धकृतशेखरां सिंहारूढां त्रिशूलाढ्यां चन्द्रघण्टां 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 यशस्विनीं
वन्दे वाञ्छितलभाया चन्द्रार्धकृतशेखरां सिंहारूढां त्रिशूलाढ्यां चन्द्रघण्टां यशस्विनीं वन्दे वाञ्छितलभाया चन्द्रार्धकृतशेखरां सिंहारूढां त्रिशूलाढ्यां चन्द्रघण्टां यशस्विनीं वन्दे वाञ्छितलभाया चन्द्रार्धकृतशेखरां सिंहारूढां त्रिशूलाढ्यां चन्द्रघण्टां यशस्विनीं वन्दे वाञ्छितलभाया चन्द्रार्धकृतशेखरां सिंहारूढां त्रिशूलाढ्यां चन्द्रघण्टां यशस्विनीं वन्दे वाञ्छितलभाया चन्द्रार्धकृतशेखरां सिंहारूढां त्रिशूलाढ्यां चन्द्रघण्टां यशस्विनीं वन्दे वाञ्छितलभाया चन्द्रार्धकृतशेखरां सिंहारूढां त्रिशूलाढ्यां चन्द्रघण्टां यशस्विनीं वन्दे वाञ्छितलभाया चन्द्रार्धकृतशेखरां सिंहारूढां त्रिशूलाढ्यां चन्द्रघण्टां यशस्विनीं वन्दे वाञ्छितलभाया चन्द्रार्धकृतशेखरां सिंहारूढां त्रिशूलाढ्यां चन्द्रघण्टां यशस्विनीं वन्दे वाञ्छितलभाया चन्द्रार्धकृतशेखरां सिंहारूढां त्रिशूलाढ्यां चन्द्रघण्टां यशस्विनीं वन्दे वाञ्छितलभाया चन्द्रार्धकृतशेखरां सिंहारूढां त्रिशूलाढ्यां चन्द्रघण्टां यशस्विनीं वन्दे वाञ्छितलभाया चन्द्रार्धकृतशेखरां सिंहारूढां त्रिशूलाढ्यां चन्द्रघण्टां यशस्विनीं